ॐ श्री गणेशाय नमः। अथ श्री गणपति शतनाम स्तोत्रम्। अस्य श्री महागणपति शतनाम स्तोत्र मंत्रस्य गणेश ऋषिः महागणपतिर्देवता नानाविधानि छन्दांसि। भूमिति बीजं तुंगमिति शक्तिः स्वाहा शक्तिरीति कीलकम्। श्री महागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः। एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः। लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः। सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः। भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः। हेरम्बः सम्बरः शम्भुर्लम्बकर्णो महाबलः। नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः। विनायको विरूपाक्षो वीरः शूरवरप्रदः। महागणपतिर्बुद्धि प्रियः क्षिप्रप्रसादनः। रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनासनः। कुमारगुरुरीशाना पुत्रो मूषकवाहनः। सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः। अभिघ्नस्तुम्बुरुः सिंहः वाहनो मोहिनीप्रियः। कटङ्कटो राजपुत्रः शाकलः शमितो मितः। कूष्माण्डशामसम्भूतिर्दुर्जयो धूर्जयो जयः। भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः। विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः। कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मवित्प्रियः। ज्येष्ठराजो निधिप्रियपतिप्रियः। हिरण्यमयि पुरारान्तस्थः सूर्यमण्डलमध्यगः। कराहति ध्वस्तसिन्धु सलिलः पुष्पदन्तभेदी। उमाङ्ककीलिकुतकी मुक्तिदः कुलिपावनः। किरीटिकुण्डलीहारी वनमाली मनोमयः। वैमुख्यहतदैत्यश्रीः पादाहतिजितत्सितिः। सद्यो जातः स्वर्णमुञ्जा मेखली दुनिमित्हृत्। दुःस्वप्नहृत् प्रसहनो गुणीनादप्रतिष्ठितः। सुरूपः सर्वनेत्राधि वासो वीरासनाश्रयः। पीताम्बरः खण्डरदः खण्डवैशाखसंस्थितः। चित्राङ्गः श्यामदशनो भालचन्द्रो हविर्भुजः। योगाधिपस्तारकस्थः पुरुषो गजकर्णकः। गणाधिराजो विजयः स्थिरो गजपतिर्ध्वजी। देवदेवः स्मरः प्राणा दीपको वायुकीलकः। विपश्चिद्वरदो नादो नादभिन्नमहाचलः। वराहर्दनो मृत्युञ्जयो व्याघ्राजिनाम्बरः। इच्छाशक्तिभवो देवा त्राता दैत्यविमर्दनः। शम्भुवक्त्रोद्भवः शम्भु कोपः शम्भुहास्यभूः। शम्भुतेजा शिवाशोका हारी गौरी सुखावहा। उमांगमलजो गौरी
तेजो भूस्वर्धुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः सम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनासनः कुमारगुरुरीशाना पुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अभिघ्नस्तुम्बुरो सिंहः वाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः शमितोमितः कूष्माण्डशामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिप्रियपतिप्रियः हिरण्यमयपुरारान्तस्थः सूर्यमण्डलमध्यगः कराहति ध्वस्तसिन्धु सलिलः पुष्पदन्तभिः उमाङ्ककीलिकुतकी मुक्तिदः कुलिपावनः किरीटिकुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदैत्यश्रीः पादाहतिजितत्सितिः सद्यो जातः स्वर्णमुञ्जा मेखली दुनिमित्हृत् दुःस्वप्नहृत् प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधि वासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थितः चित्राङ्गः श्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिर्ध्वजी देवदेवः स्मरः प्राणा दीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहर्दनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवा त्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भु कोपः शम्भुहास्यभूः शम्भुतेजा शिवाशोका हारी गौरी सुखावहा उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो
गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः सम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धि प्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनासनः कुमारगुरुरीशाना पुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अभिघ्नस्तुम्बुरुः सिंहः वाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः शमितोमितः कूष्माण्डशामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिप्रियपतिप्रियः हिरण्यमयपुरारान्तस्थः सूर्यमण्डलमध्यगः कराहति ध्वस्तसिन्धु सलिलः पुष्पदन्तभेद उमाङ्ककीलिकुतकी मुक्तिदः कुलिपावनः किरीटिकुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदैत्यश्रीः पादाहतिजितत्सितिः सद्यो जातः स्वर्णमुञ्जा मेखली दुनिमित्हृत् दुःस्वप्नहृत् प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधि वासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थितः चित्राङ्गः श्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिर्ध्वजी देवदेवः स्मरः प्राणा दीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहर्दनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवा त्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भु कोपः शम्भुहाशभूः शम्भुतेजा शिवाशोका हारी गौरी सुखावः उमाङ्गमलजो गौरी तेजो भूस्वरधुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः सम्बरः शम्भुर्लम्बकर्णो
लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनासनः कुमारगुरुरीशाना पुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अभिघ्नस्तुम्बुरो सिंहः वाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः शमितोमितः कूष्माण्डशामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिप्रियपतिप्रियः हिरण्यमयपुरारान्तस्थः सूर्यमण्डलमध्यगः कराहति ध्वस्तसिन्धु सलिलः पुष्पदन्तभिः उमाङ्ककीलिकुतकी मुक्तिदः कुलिपावनः किरीटिकुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदैत्यश्रीः पादाहतिजितत्सितिः सद्यो जातः स्वर्णमुञ्जा मेखली दुनिमित्हृत् दुःस्वप्नहृत् प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधि वासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थितः चित्राङ्गः श्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिर्ध्वजी देवदेवः स्मरः प्राणा दीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहर्दनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवा त्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भु कोपः शम्भुहाशभूः शम्भुतेजा शिवाशोका हारी गौरी सुखावः उमाङ्गमलजो गौरी तेजो भूस्वरधुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः सम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष
उमापुत्रो घनासनः कुमारगुरुरीशाना पुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अभिघ्नस्तुम्बुरुः सिंहः वाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः शमितोमितः कूष्माण्डशामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिप्रियपतिप्रियः हिरण्यमयपुरारान्तस्थः सूर्यमण्डलमध्यगः कराहति ध्वस्तसिन्धु सलिलः पुष्पदन्तभेद उमाङ्ककीलिकुतकी मुक्तिदः कुलिपावनः किरीटिकुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदैत्यश्रीः पादाहतिजितत्सितिः सद्यो जातः स्वर्णमुञ्जा मेखली दुनिमित्हृत् दुःस्वप्नहृत् प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधि वासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थितः चित्राङ्गः श्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिर्ध्वजी देवदेवः स्मरः प्राणा दीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहर्दनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवा त्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भु कोपः शम्भुहाशभूः शम्भुतेजा शिवाशोका हारी गौरी सुखावः उमाङ्गमलजो गौरी तेजो भूस्वरधुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनासनः कुमारगुरुरीशाना पुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अभिघ्नस्तुम्बुरुः सिंहः वाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः
शाकलः शमितो मितः कूष्माण्डशामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिप्रियपतिप्रियः हिरण्यमयपुरारान्तस्थः सूर्यमण्डलमध्यगः कराहति ध्वस्तसिन्धु सलिलः पुष्पदन्तभिः उमाङ्ककीलिकुतकी मुक्तिदः कुलिपावनः किरीटिकुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदैत्यश्रीः पादाहतिजितत्सितिः सद्यो जातः स्वर्णमुञ्जा मेखली दुनिमित्हृत् दुःस्वप्नहृत् प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधि वासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थितः चित्राङ्गः श्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिर्ध्वजी देवदेवः स्मरः प्राणा दीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहर्दनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवा त्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भु कोपः शम्भुहाशभूः शम्भुतेजा शिवाशोका हारी गौरी सुखावः उमाङ्गमलजो गौरी तेजो भूस्वरधुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः सम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनासनः कुमारगुरुरीशाना पुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अभिघ्नस्तुम्बुरो सिंहः वाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः शमितो मितः कूष्माण्डशामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो
ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिप्रियपतिप्रियः हिरण्यमयपुरारान्तस्थः सूर्यमण्डलमध्यगः कराहति ध्वस्तसिन्धु सलिलः पुष्पदन्तभेद उमाङ्ककीलिकुतकी मुक्तिदः कुलिपावनः किरीटिरी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदैत्यश्रीः पादाहतिजितत्सितिः सद्यो जातः स्वर्णमुञ्जा मेखली दुनिमित्हृत् दुःस्वप्नहृत् प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधि वासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थितः चित्राङ्गः श्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिर्ध्वजी देवदेवः स्मरः प्राणा दीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहर्दनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवा त्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भु कोपः शम्भुहाशभूः शम्भुतेजा शिवाशोका हारी गौरी सुखावः उमाङ्गमलजो गौरी तेजो भूस्वरधुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनासनः कुमारगुरुरीशाना पुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अभिघ्नस्तुम्बुरो सिंहः वाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः शमितोमितः कूष्माण्डशामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिप्रियपतिप्रियः हिरण्यमयपुरारान्तस्थः सूर्यमण्डलमध्यगः कराहति ध्वस्तसिन्धु सलिलः पुष्पदन्तभेद उमाङ्ककीलिकुतकी
मुक्तिदः कुलिपावनः किरीटिकुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदैत्यश्रीः पादाहतिजितत्सितिः सद्यो जातः स्वर्णमुञ्जा मेखलीदुनिमित्हृत् दुःस्वप्नहृत् प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधि वासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थितः चित्राङ्गः श्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिर्ध्वजी देवदेवः स्मरः प्राणा दीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहर्दनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवा त्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भु कोपः शम्भुहाशभूः शम्भुतेजा शिवाशोका हारी गौरी सुखावहा उमाङ्गमलजो गौरी तेजो भूस्वरधुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनासनः कुमारगुरुरीशाना पुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अभिघ्नस्तुम्बुरो सिंहः वाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः शमितोमितः कूष्माण्डशामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां ऋषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिप्रियपतिप्रियः हिरण्यमयपुरारान्तस्थः सूर्यमण्डलमध्यगः कराहति ध्वस्तसिन्धु सलिलः पुष्पदन्तभिः उमाङ्ककीलिकुतकी मुक्तिदः कुलिपावनः किरीटिकुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदैत्यश्रीः पादाहतिजितत्सितिः सद्यो जातः स्वर्णमुञ्जा मेखलीदुनिमित्हृत् दुःस्वप्नहृत् प्रसहनो
गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधि वासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थितः चित्रांगः श्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिर्ध्वजी देवदेवः स्मरः प्राणा दीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहर्दनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवा त्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भु कोपः शम्भुः शभुः शम्भुतेजा शिवाशोका हारी गौरी सुखावः उमाङ्गमलजो गौरी तेजो भूस्वरधुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः।